सदृशो भानुः
कोटा दिवाकरः हरिद्वसा सहस्रार्ची सप्तसप्तिर्मरीचिमा तिमिरोन्मदन शंभु सप्ताष्टमार्ताण्डां सुमा हिरण्यगर्भ शिशिर सप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्खः शिशिरनाशनः व्योमनाथस्तमो वेधि रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधि प्लवङ्गमः पादपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा महिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे बास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय भग्नये विश्वकर्मणि नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे नाशाय केशवैभूतं तथैव सृजति प्रभुः गायत्येष तपत्येष पश्यत्येष गभस्तिभिः एष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च कतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु रविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघव पूजया स्वैरमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एव मुक्त्या तदागस्तो जगाम च यथागतम् एतच्छत्वा महादेज नष्टशोको धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान् त्रिराचम्य शुचिः भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमन् सर्वयत् न महतावधे तस्य द्रुतोऽभवत्
अधर विवद निरीक्ष रामं मुदितमानः परमं प्रहुषमानः निशीचरपति संशयं विदित्वा सुरगण मध्य गतोत्सर्वरेति समुद्र
अत्यन्तं देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदत्तालो यमः सोमो ह्यपाम्पतिः इन्द्रो बसवः सान्ध्या अश्विनौ मारुतो मनुः वायुर्वह्निः प्रजाः प्राणा ऋतुकर्ता प्रभाकरः सविता सूर्याः खगः पूषा खपस्तिमान् सुवर्ण सदृशो भानुः सुवर्ण रेता दिवाकरः हरिद्वसा सहस्राक्षी सप्त सप्तिर्मरीचिमान् तिमिरोन्मथन शम्भु सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भ शिशिर सप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्खः शिशिरनाशनः व्योमनाथस्तमो वेधि रुक्मतु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधि प्लवङ्गमः पातपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे वास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वग्नये विश्वकर्मणि नमस्तमोघिनिघ्नाय रवये लोकसाक्षिणे नासाय केशवैभूतम् तथैव सृजति प्रभुः गायत्येष तपत्येष वर्षत्येष गभस्तिभिः येष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च कतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वयेषु रविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघव पूजया स्वैनमेकाग्रो देवदेवं जगत्पतिं
एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि। एव मुक्त्या तदागस्तो जगाम च यथागतम्। एतत् छत्वा महादेजा नष्टशोको भवत्तरा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान्। त्रिराचम्य शुचिद् भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमन्। सर्वयत्नेन महता वधे तस्य द्रुतोऽभवत्। अधरविवद निरीक्ष रामं मुदितमानः परमं प्रहृशमाणः। निशीचरपति संशयं विदित्वा सुरगणमध्य गतोत्सर्वरेति। चिन्तया स्थितं रावणं चाग्रतो दुष्ट
समुदाय समुपस्थितं दैवतेश्च समागम्य द्रष्टुमप्यागतोरणं उपागम्य हविद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो सुगुह्यं सनातनं येन सर्वान् नरीन् वत्सा समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रु विनाशनं जयावहं जपे नित्यमक्षयं परमं शुभं सर्वमंगलमांगल्यं सर्वपाप प्रणाशनं चिंताशोक प्रशमना मयूर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पादिहवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदत्तालो यमः सोमो ह्यपाम्पतिः नरो वसवः सान्ध्या अश्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खपस्तिमान् सुवर्ण सदृशो भानुः सुवर्णरेता दिवाकरः हरिद्वसा सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भू सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भशिशिरसप्तनो भास्करो रविः अग्निगर्भोदिते पुत्रा शङ्कः शिशिरनाशनः व्योमनाथस्तमो वेधि रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः पातपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा महिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे वास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वग्नये विश्वकर्मणि नमस्तमोघिनिघ्नाय रवये लोकसाक्षिणे
नासायत्येष वैभूतं तथैव सृजति प्रभुः प्रायत्येष तपत्येष पश्यत्येष गभस्तिभिः येष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च कतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वयेषु प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघव पूजया स्वैरमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एव मुक्त्या तदागस्तो जगाम च यथागतम् एतच्छत्वा महादेजा नष्टतो मास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान् त्रिराचम्य शुचिः भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमन् सर्वयत् न महता वधे तस्य द्रुतो भवत् अधरविवद निरीक्ष्य रामं मुदितमानः परमं प्रहृशमाणः निशीचरपति संशयं विदित्वा सुरगणमध्य गतो सर्वरेति
समरे चिंतया स्थितं रावणं जाग्रतो दुष्ट्या युद्धाय समुपस्थितं दैवतेस्य समागम्य द्रष्टुमप्यागतो रणं उपागम्य पवित्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो श्रुतुह्यं सनातनं येन सर्वान् नरीन् वत्सा समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यमक्षयं परमं शुभं सर्वमंगलमांगल्यं सर्वपाप प्रणाशनं चिंता शोक प्रशमना मयूरवर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पाति हवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदत्तालो यमः सोमो ह्यपाम्पतिः नरो वसवः सान्ध्या अश्विनौ मारुतो मनुः वायुर्वह्नि प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खपस्तिमान् सुवर्ण सदृशो भानुः सुवर्ण रेता दिवाकरः हरिद्वसा सहस्रार्ची सप्त सप्तिर्मरीचिमान् तिमिरोन्मथन शंभु सप्ताष्टमार्ताण्डां सुमान् हिरण्यगर्भ शिशिर सप्तनो भास्करो रविः अग्निगर्भोदिते पुत्रा शङ्कः शिशिरनाशनः व्योमनाथस्तमो वेधि रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे बास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वग्नये विश्वकर्मणि
समस्तमोहिनिघ्नाय रवये लोकसाक्षिणे नासाय क्लेश वैभूतं तथैव सृजति प्रभुः जायत्येष तपत्येष पश्यत्येष गभस्तिभिः येष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च कतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु कविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघव पूजया स्वैरमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एव मुक्त्या तदागस्तो जगाम च यथागतम् एतच्छत्वा महादेजा नष्टतो मास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान् त्रिराचम्या शुचिः भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमन् सर्वयत् न महतावधे तस्य द्रुतो भवत् अधरविवद निवीक्ष रामं मुदितमानः परमं प्रहृशमाणः निशीचरपति संशयं विदित्वा सुरगणमध्यगतोत्सर्वरे